सजमान्यजमान्यस्य हरितसुगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी राजराजेश्वरी नाम्नीं कुमारस्य साई सुब्रह्मण्यादित्यनामधेयस्य शीघ्रमेव विवाहयोग्यता सिद्ध्यर्थं ग्रन्थशिलगोत्रोद्भवस्य लक्ष्मीकृष्णकुमारनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्नीं कुमारस्य पवनकुमारनामधेयस्य धर्मपत्नी रवलीनाम्नीं सन्तानप्राप्तिसिद्ध्यर्थं सह कुटुम्बानां विश्वक्षेणगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी उषाराणीनाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं पुनगशिलगोत्रोद्भवस्य वेङ्कटरत्नं नामधेयस्य धर्मपत्नी सारिकादीप्तीनाम्नीं कुमारस्य कोमलसायिनामधेयस्य सह कुटुम्बानां जम्पालगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी विजयलक्ष्मीनाम्नीं कुमारस्य वेङ्कटानिलकुमारनामधेयस्य धर्मपत्नी हेमलतानाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं वंशीकृष्णनामधेयस्य विवाहयोग्यतासिद्ध्यर्थं रघुकुलगोत्रोद्भवस्य शर्मारावनामधेयस्य धर्मपत्नी कादरम्मानाम्नीं कुमारस्य विघ्नेशनामधेयस्य गोपीचन्द्रनामधेयस्य शीघ्रमेव विवाहयोग्यतासिद्ध्यर्थं रघुकुलगोत्रोद्भवस्य नागलक्ष्मीनाम्नीं कुमारस्य सुरेशनामधेयस्य धर्मपत्नी जयन्तीनाम्नीं चिरञ्जीविनः सोनुश्रीनामधेयस्य लक्ष्मीवर्मनामधेयस्य वेङ्कटरमणारावनामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी कोटेश्वरम्मानाम्नीं कुमारस्य शरणबाबुनामधेयस्य धर्मपत्नी भवानीनाम्नीं चिरञ्जीविनः पाणिदेवांशनामधेयस्य वृत्तिकानाम्नीं सह कुटुम्बानां पैडपालगोत्रोद्भवस्य नागराजनामधेयस्य धर्मपत्नी पद्मावतीनाम्नीं कुमारस्य किरणकुमारनामधेयस्य धर्मपत्नी श्रीशानाम्नीं चिरञ्जीविनः हैग्रीवनामधेयस्य राजकुमारनामधेयस्य धर्मपत्नी ऊर्मिलानाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं पुरुषलगोत्रोद्भवस्य प्रसादनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्नीं कुमारस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी देवीकुमारीनाम्नीं चिरञ्जीविनः बालशशाङ्कशेखरनामधेयस्य मुक्तेश्वररावनामधेयस्य धर्मपत्नी वर्षानाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य दुर्गाप्रसादनामधेयस्य धर्मपत्नी सुजातानाम्नीं चिरञ्जीविनः पूर्णसाई कृष्णनामधेयस्य दिव्यवाणीनाम्नीं वसन्तपल्लवीनाम्नीं सह कुटुम्बानां विरजालगोत्रोद्भवस्य नाञ्चारयनामधेयस्य धर्मपत्नी लक्ष्मीदेवीनाम्नीं कुमारस्य शिवसुब्रह्मण्यं नामधेयस्य धर्मपत्नी अनुषानाम्नीं चिरञ्जीविनः मुकेशनामधेयस्य गीतश्रीनाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी जुवेदानाम्नीं चिरञ्जीविनः हेमन्तिनीनाम्नीम् अखिलेशनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य साम्बशिवरावनामधेयस्य धर्मपत्नी शिवनागेन्द्रम्मानाम्नीं कुमारस्य ज्ञानेश्वरलक्ष्मीनारायणनामधेयस्य दीपिकश्रीनाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य रामकृष्णनामधेयस्य धर्मपत्नी बालम्मानाम्नीं कुमारस्य वेङ्कटरमणानामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटरमणारावनामधेयस्य धर्मपत्नी नारायणम्मानाम्नीं कुमारस्य गोपीचन्द्रनामधेयस्य धर्मपत्नी श्रीशानाम्नीं चिरञ्जीविनः अयान् श्रीरामनामधेयस्य हन्यप्रकृतीनाम्नीं सह कुटुम्बानां मट्टिनीलगोत्रोद्भवस्य सुधाकरवर्मनामधेयस्य धर्मपत्नी लक्ष्मीराज्यं नाम्नीं कुमारस्य हनुमान् प्रसादनामधेयस्य धर्मपत्नी नागलक्ष्मीनाम्नीं चिरञ्जीविनः नागवेङ्कट नितिन्नामधेयस्य षण्मुखप्रियानाम्नीं सह कुटुम्बानां मीनकालगोत्रोद्भवस्य किशोरनामधेयस्य धर्मपत्नी राधिकानाम्नीं चिरञ्जीविनः तनुश्रीनाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य साम्राज्यं नाम्नीं कुमारस्य नागेश्वररावनामधेयस्य धर्मपत्नी सुजातानाम्नीं कुमारस्य मणिकिशोरनामधेयस्य पूर्णकामाक्षीनाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य चलमय्यनामधेयस्य धर्मपत्नी सावित्रम्मानाम्नीं कुमारस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी नागराणीनाम्नीं चिरञ्जीविनः लक्ष्मीनरहरिनामधेयस्य पवनकल्याणनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटशिवारेड्डय्यनामधेयस्य धर्मपत्नी चन्द्रवल्लीनाम्नीं कुमारस्य नागगोपीनाथनामधेयस्य धर्मपत्नी सुनीतानाम्नीं चिरञ्जीविनः जिगन्तीनाम्नीं सह कुटुम्बानां श्रीशैलगोत्रोद्भवस्य वेङ्कटेश्वरम्मानाम्नीं कुमारस्य हेमवन्तुनामधेयस्य सह कुटुम्बानां विष्णुपालगोत्रोद्भवस्य शकुन्तलानाम्नीं कुमारस्य वीरराघवय्यनामधेयस्य धर्मपत्नी त्रिपतम्मानाम्नीं कुमारस्य मोहनवेङ्कटतेजानामधेयस्य नरेन्द्रनामधेयस्य सह कुटुम्बानां कनिगलगोत्रोद्भवस्य प्रसादनामधेयस्य धर्मपत्नी मीनाक्षीनाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं पुरुषलगोत्रोद्भवस्य मातृकानां सीतारामम्मानाम्नीं कुमारस्य कोटेश्वररावनामधेयस्य सह कुटुम्बानां वल्लभलगोत्रोद्भवस्य शङ्करनाथनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्नीं कुमारस्य पोलिराजनामधेयस्य धर्मपत्नी पार्वतीनाम्नीं चिरञ्जीविनः पूजितानाम्नीं भावनानाम्नीं उमा श्रीनाथनामधेयस्य वेङ्कटकृष्णप्रसादनामधेयस्य धर्मपत्नी लक्ष्मीत्रिवेणीनाम्नीं चिरञ्जीविनः दारिद्राणीनाम्नीं जयवेङ्कटसायिनाथनामधेयस्य सह कुटुम्बानां पैडपालगोत्रोद्भवस्य पोलिराजनामधेयस्य धर्मपत्नी अञ्जनीनाम्नीं चिरञ्जीविनः विजयरामराजनामधेयस्य फलिराजनामधेयस्य माधवराजनामधेयस्य सह कुटुम्बानां कन्निङ्गलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी अच्युतमहालक्ष्मीनाम्नीं कुमारस्य रवितेजानामधेयस्य सह कुटुम्बानां वीरजटलगोत्रोद्भवस्य छायानाथवर्मनामधेयस्य धर्मपत्नी राधादेवीनाम्नीं कुमारस्य नरेशनामधेयस्य धर्मपत्नी रूपवतीनाम्नीं चिरञ्जीविनः दक्षितवेङ्कटसायिनामधेयस्य ईशानाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य मातृकानां सम्पूर्णम्मानाम्नीं कुमारस्य साम्बशिवरावनामधेयस्य धर्मपत्नी विजयलक्ष्मीनाम्नीं कुमारस्य कोटेश्वरसायिकृष्णनामधेयस्य सौम्यश्रीनाम्नीं सह कुटुम्बानां
तङ्गिल्लगोत्रोद्भवस्य लक्ष्मीकान्तम्मानाम्निं कुमारस्य मोहन्नामधेयस्य धर्मपत्नी रोहिणीनाम्निं चिरञ्जीविनः पार्थसारथिनामधेयस्य नारायणश्रीनाम्निं चन्द्रविद्यानाम्निं सह कुटुम्बानां कोणालगोत्रोद्भवस्य महेश्वररावनामधेयस्य धर्मपत्नी लक्ष्मीपार्वतीनाम्निं कुमारस्य नरेन्द्रनामधेयस्य धर्मपत्नी भानुजानाम्निं चिरञ्जीविनः ऋद्वेदिसागिनामधेयस्य जयश्रिता हरिचन्द्रानाम्निं जितेन्द्रनामधेयस्य धर्मपत्नी प्रसन्नसायिनाम्निं चिरञ्जीविनः चैत्रिकानाम्निं तेजनिरुद्रामधेयस्य सह कुटुम्बानां कन्निङ्गलगोत्रोद्भवस्य राजेश्वरीनाम्निं कुमारस्य कुमारस्वामिनामधेयस्य धर्मपत्नी गौतमीनाम्निं चिरञ्जीविनः वैष्णवीनाम्निं हिमश्रीनाम्निं ज्योत्स्ननागश्रीनाम्निं सह कुटुम्बानां कोणालगोत्रोद्भवस्य रामकृष्णनामधेयस्य धर्मपत्नी सुधाराणीनाम्निं कुमारस्य राघवेन्द्ररावनामधेयस्य धर्मपत्नी भाग्यलक्ष्मीनाम्निं नागचैतन्यनामधेयस्य नागवैष्णवीनाम्निं सह कुटुम्बानां कोणालगोत्रोद्भवस्य कुमारस्वामिनामधेयस्य धर्मपत्नी राजलक्ष्मीनाम्निं कुमारस्य वीरवेङ्कटतरुणकुमारनामधेयस्य सह कुटुम्बानां पस्पनोलगोत्रोद्भवस्य शङ्कररावनामधेयस्य धर्मपत्नी श्रीलक्ष्मीनाम्निं कुमारस्य राघवनामधेयस्य पद्मस्नेहानाम्निं सह कुटुम्बानां कन्निङ्गलगोत्रोद्भवस्य वेङ्कटनागेश्वररावनामधेयस्य धर्मपत्नी विजयलक्ष्मीनाम्निं कुमारस्य शिवरामकृष्णप्रसादनामधेयस्य धर्मपत्नी अनुषानाम्निं चिरञ्जीविनः जस्मितश्रीलक्ष्मीनाम्निं मिथुनश्रीनाम्निं रमेशनामधेयस्य धर्मपत्नी अनुषानाम्निं चिरञ्जीविनः हेमधरिश्रीनाम्निं सह कुटुम्बानां न्यावलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी रामलक्ष्मीनाम्निं कुमारस्य विक्रान्तनामधेयस्य विरांशनामधेयस्य सह कुटुम्बानां पश्यन्तलगोत्रोद्भवस्य वेङ्कटरावनामधेयस्य धर्मपत्नी रागराजकुमारीनाम्निं कुमारस्य नरेशनामधेयस्य धर्मपत्नी साईहिमदानाम्निं चिरञ्जीविनः षण्मुखसायिनामधेयस्य अच्युतसायिनामधेयस्य पितॄणाम् अञ्जयनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य मोहनकृष्णप्रसादनामधेयस्य धर्मपत्नी नागलक्ष्मीनाम्निं कुमारस्य दिव्याञ्जलीनाम्निं लक्ष्मणसायिनामधेयस्य सह कुटुम्बानां कोमनालगोत्रोद्भवस्य शिवरामकृष्णनामधेयस्य धर्मपत्नी नागगायत्रीनाम्निं चिरञ्जीविनः ईश्वरी नवीनानाम्निं नागसायिशरणराजनामधेयस्य मातृकानां वीरम्मानाम्निं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य गोविन्दराजनामधेयस्य धर्मपत्नी सुलोचनानाम्निं कुमारस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी नन्दिनीनाम्निं चिरञ्जीविनः तनिष्कानाम्निं रुद्रांशकार्तिकेयनामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य पोतराजवर्मनामधेयस्य धर्मपत्नी वेङ्कटकुमारीनाम्निं कुमारस्य निगमानाम्निं जशिकानाम्निं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य जगदीशनामधेयस्य धर्मपत्नी रमादेवीनाम्निं चिरञ्जीविनः राजन्नामधेयस्य हरिचरन्नामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य बाबूरामनामधेयस्य धर्मपत्नी वेङ्कटलक्ष्मीकुमारीनाम्निं कुमारस्य गोपीनामधेयस्य धर्मपत्नी सुधाराणीनाम्निं चिरञ्जीविनः डिम्पूनेश्वितानाम्निं प्रसन्नानाम्निं शीघ्रमेव विवाहयोग्यतासिद्ध्यर्थं सिनिशट्लगोत्रोद्भवस्य माणिक्यारावनामधेयस्य धर्मपत्नी वेङ्कटकुमारीनाम्निं चिरञ्जीविनः साईमधुहर्षनामधेयस्य धर्मपत्नी लक्ष्मीभवानीनाम्निं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं हनुमन्तरावनामधेयस्य विवाहयोग्यतासिद्ध्यर्थं पुनुकुलगोत्रोद्भवस्य गिरिजम्मानाम्निं कुमारस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी मल्लेश्वरीनाम्निं कुमारस्य श्रीलक्ष्मी साई श्रीनिवासनामधेयस्य नागज्योतिनाम्निं गोपय्यनामधेयस्य चरन्नामधेयस्य सह कुटुम्बानां बैडिपालगोत्रोद्भवस्य वेङ्कय्यनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्निं कुमारस्य अङ्कमोहनरावनामधेयस्य धर्मपत्नी श्रीलक्ष्मीप्रणवीनाम्निं चिरञ्जीविनः कार्तीशायिनामधेयस्य बालगोपीनामधेयस्य धर्मपत्नी समेतस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य मधुसूदनरावनामधेयस्य धर्मपत्नी वेङ्कटकुमारीनाम्निं कुमारस्य यतिनागराजनामधेयस्य धर्मपत्नी बिन्धूनाम्निं चिरञ्जीविनः दिवांशीनाम्निं प्रकाशनामधेयस्य दिव्यलक्ष्मीनाम्निं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य मातृकानां भूलक्ष्मीनाम्निं कुमारस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी त्रिवेणीनाम्निं चिरञ्जीविनः ऋत्विका कार्तिकेयनामधेयस्य पोतराजनामधेयस्य धरानुषानाम्निं पार्थिकानामधेयस्य सूर्यवर्धनराजनामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य साम्बमूर्तिनामधेयस्य धर्मपत्नी सुजातानाम्निं चिरञ्जीविनः वर्षानाम्निं कृतीनाम्निं रोहणनागमञ्जुनामधेयस्य सह कुटुम्बानां नहपौनसगोत्रोद्भवस्य रामकृष्णमाचार्यनामधेयस्य धर्मपत्नी मञ्जुलादेवीनाम्निं चिरञ्जीविनः वसुन्धरानाम्निं नागसाई श्रीनाम्निं उन्नत उद्योगयोग्यतासिद्ध्यर्थं पेरिङ्गलगोत्रोद्भवस्य साम्बशिवरावनामधेयस्य धर्मपत्नी तिरुपतम्मानाम्निं कुमारस्य रुक्मिणीरावनामधेयस्य धर्मपत्नी उज्ज्वला किरण्मयीनाम्निं सह कुटुम्बानां सुलालगोत्रोद्भवस्य भावनारायणनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्निं कुमारस्य श्रीनिवासनामधेयस्य धर्मपत्नी सौजन्यानाम्निं चिरञ्जीविनः भव्यभुवनेश्वरीनाम्निं शशिधरनामधेयस्य श्रमणकण्ठनामधेयस्य सह कुटुम्बानां पश्चिन्तलगोत्रोद्भवस्य बसवपुन्नम्मानाम्निं कुमारस्य अप्पारावनामधेयस्य धर्मपत्नी शिवपार्वतीनाम्निं चिरञ्जीविकुमारस्य वंशीकृष्णामधेयस्य धर्मपत्नी अनुषानाम्निं चिरञ्जीविनः महेश्वरीनाम्निं नीलकण्ठेश्वरनामधेयस्य सह कुटुम्बानां भूचन्द्रगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्निं कुमारस्य नागमल्लिकार्जुनरावनामधेयस्य धर्मपत्नी प्रीतीनाम्निं सत्सन्तानप्राप्तिसिद्ध्यर्थं विष्णुपालगोत्रोद्भवस्य किरण्कुमारनामधेयस्य धर्मपत्नी लक्ष्मीप्रसन्नानाम्निं चिरञ्जीविनः मोहनकृष्णनामधेयस्य साई वेङ्कटमनोहरनामधेयस्य
सह कुटुम्बानां पुरुषलगोत्रोद्भवस्य रामाराव नामधेयस्य धर्मपत्नी गोवर्धनी नाम्नीं कुमारस्य लीलाकृष्ण नामधेयस्य गौतम नामधेयस्य सह कुटुम्बानां पुरुषलगोत्रोद्भवस्य वेङ्कटपुण्यय नामधेयस्य धर्मपत्नी सीतारामम्मा नाम्नीं कुमारस्य शिवय्य नामधेयस्य धर्मपत्नी दिव्या नाम्नीं सह कुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य नाञ्चारम्मा नाम्नीं कुमार्याः लक्ष्मी हिमबिन्दु नाम्नीं यशवन्त नामधेयस्य लीला वेङ्कटसलक्ष्मी साई नामधेयस्य सह कुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य आचार्य नामधेयस्य धर्मपत्नी नागलक्ष्मी नाम्नीं कुमामातृकानां वीरलक्ष्मी नाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं वेगलगोत्रोद्भवस्य पुन्नाराव नामधेयस्य धर्मपत्नी महालक्ष्मी नाम्नीं कुमारस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी वैष्णवी नाम्नीं चिरञ्जीविनः पुनर्विका नाम्नीं जीवांश कार्तिक नामधेयस्य पुरुषलगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी साम्राज्यं नाम्नीं कुमारस्य गोपिराज नामधेयस्य धर्मपत्नी सरोजिनी नाम्नीं सत्सन्तानप्राप्तिसिद्ध्यर्थं मुदिनलगोत्रोद्भवस्य जयबाबु नामधेयस्य धर्मपत्नी पार्वती नाम्नीं कुमार विनयालगोत्रोद्भवस्य सुधीर नामधेयस्य धर्मपत्नी तेजस्वी नाम्नीं जितेशी नामधेयस्य सह कुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य गोपी नामधेयस्य धर्मपत्नी श्रीधर्मतम्मा नाम्नीं कुमार्याः काव्यश्री नाम्नीं गगन प्रेम कुमार नामधेयस्य सह कुटुम्बानां पैडिपालगोत्रोद्भवस्य गंगाधरराव नामधेयस्य शीघ्रमेव उन्नत प्रभुत्व उद्योग योग्यता सिद्ध्यर्थं धर्मपत्नी कोकिला नाम्नीं चिरञ्जीविनः मनोहर नायडु नामधेयस्य अक्षरा नाम्नीं सह कुटुम्बानां काश्यपगोत्रोद्भवस्य कार्तिक नामधेयस्य धर्मपत्नी अनुषा नाम्नीं शीघ्रमेव सत्सन्तानप्राप्तिसिद्धिद्वारा उन्नत आरोग्य योग्यता फलसिद्धिद्वारा अष्टैश्वर्य योग्यता सिद्ध्यर्थं कौण्डिन्यसगोत्रोद्भवस्य वीरबाबु नामधेयस्य धर्मपत्नी नागतुलसी नाम्नीं चिरञ्जीविनः वर्षा नाम्नीं वीरलक्ष्मी नरसिंह नामधेयस्य सह कुटुम्बानां पश्चिमतलगोत्रोद्भवस्य शिवानु नामधेयस्य धर्मपत्नी नागपद्मा नाम्नीं कुमारस्य वेङ्कटसुब्बाराव नामधेयस्य धर्मपत्नी लक्ष्मी नाम्नीं सत्सन्तानप्राप्तिसिद्ध्यर्थं वल्लभलगोत्रोद्भवस्य साईबाबु नामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मा नाम्नीं कुमारस्य ईश्वरसन्दीप नामधेयस्य सह कुटुम्बानां कोनालगोत्रोद्भवस्य वेङ्कटरत्नम्मा नाम्नीं कुमारस्य नागराज नामधेयस्य धर्मपत्नी राणी नाम्नीं चिरञ्जीविनः शिवपार्वती नाम्नीं पूर्णचन्द्रराव नामधेयस्य सह कुटुम्बानां कोनालगोत्रोद्भवस्य चिट्टम्मा नाम्नीं कुमारस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी अरुणा नाम्नीं चिरञ्जीविनः पूजिता नाम्नीं शिवस्वाती नाम्नीं सह कुटुम्बानां कोनालगोत्रोद्भवस्य नाञ्चारय नामधेयस्य धर्मपत्नी शिवा नाम्नीं कुमारस्य रमेश नामधेयस्य धर्मपत्नी प्रमीला नाम्नीं कुमारस्य ज्ञानेश्वर नामधेयस्य लक्ष्मीधर्मतम्मा नाम्नीं सह कुटुम्बानां कमण्डलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी वेङ्कटसुब्बम्मा नाम्नीं कुमारस्य नागराज नामधेयस्य धर्मपत्नी लक्ष्मीश्रवन्ती नाम्नीं कुमारस्य साईचरण नामधेयस्य भव्यश्री नाम्नीं सह कुटुम्बानां मुनगालगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी शिवपार्वती नाम्नीं कुमारस्य अशोककुमार नामधेयस्य धर्मपत्नी त्रिवेणी नाम्नीं चिरञ्जीविनः पुनीतिकागन् नामधेयस्य सह कुटुम्बानां कोनालगोत्रोद्भवस्य वेङ्कटराज नामधेयस्य धर्मपत्नी रामकृष्ण यजमानस्य वेङ्कटराज नामधेयस्य कुमारस्य रामकृष्ण नामधेयस्य धर्मपत्नी अनिला नाम्नीं चुमा चिरञ्जीविनः लास्यप्रिया नाम्नीं रोहन् श्रीवत्स नामधेयस्य रोहित कार्तिक नामधेयस्य सह कुटुम्बानां कोनालगोत्रोद्भवस्य सामशिवराव नामधेयस्य धर्मपत्नी ईश्वरम्मा नाम्नीं कुमारस्य मोहनकृष्णप्रसाद नामधेयस्य धर्मपत्नी नागलक्ष्मी नाम्नीं कुमार्याः दिव्यांजलि नाम्नीं लक्ष्मणसाई नामधेयस्य सह कुटुम्बानां पुरुषलगोत्रोद्भवस्य वेङ्कटसुब्बाराव नामधेयस्य धर्मपत्नी लक्ष्मी नाम्नीं कुमारस्य नागराज नामधेयस्य धर्मपत्नी नागतुलसी नाम्नीं चिरञ्जीविनः उमा सात्विक नामधेयस्य तारा नाम्नीं सह कुटुम्बानां कोनालगोत्रोद्भवस्य रामबाबु नामधेयस्य धर्मपत्नी कृष्णकुमारी नाम्नीं चिरञ्जीविनः रोहित नामधेयस्य सह कुटुम्बानां सारन्दलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी नागवनी नाम्नीं कुमारस्य संजय नामधेयस्य प्रेमचन्द्र नामधेयस्य सह कुटुम्बानां सुलालगोत्रोद्भवस्य गोवर्धनराव नामधेयस्य धर्मपत्नी वेङ्कटरमणा नाम्नीं कुमारस्य नागधरनामधेयस्य हेमन्तसाई नामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य शिवकृष्ण नामधेयस्य धर्मपत्नी लक्ष्मीनागरी नाम्नीं सह कुटुम्बानां कण्णिङ्गलगोत्रोद्भवस्य रागेश्वरराव नामधेयस्य धर्मपत्नी शिवनागेन्द्रम्मा नाम्नीं चिरञ्जीविनः जाह्नवी साई नाम्नीं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य कनकलक्ष्मी नाम्नीं कुमारस्य रामगोपीनामधेयस्य धर्मपत्नी संध्याराणी नाम्नीं चिरञ्जीविनः अश्विन्नामधेयस्य देवांशिता नाम्नीं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य श्रीरामरुणामधेयस्य धर्मपत्नी नाञ्चारम्मा नाम्नीं कुमारस्य मनोजकुमार नामधेयस्य धर्मपत्नी कौसल्या नाम्नीं कुमार्याः कुशितमनोज नामधेयस्य हिन्द्रिका हर्षा नामधेयस्य राहुलवर्मा नामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी स्वाती नाम्नीं कुमारस्य भानुवेङ्कटक्रान्ति नामधेयस्य चरिष्मा नाम्नीं सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य राधाकृष्ण नामधेयस्य धर्मपत्नी चन्द्रावती नाम्नीं कुमारस्य लोकेश नामधेयस्य लीला सत्यप्रसाद नामधेयस्य शीघ्रमेव विवाहयोग्यता सिद्ध्यर्थं वेजलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी नागसुलोचना नाम्नीं कुमारस्य वेङ्कटवसन्तलक्ष्मी नाम्नीं वेङ्कटमणि नामधेयस्य सह कुटुम्बानां
कोणालगोत्रोद्भवस्य रमेशबाबुनामधेयस्य धर्मपत्नी शान्तकुमारीनाम्नीं कुमारस्य श्रीनाथनामधेयस्य रामबाबुनामधेयस्य श्रावणीनाम्नीं सह कुटुम्बानां पुरुषलगोत्रोद्भवस्य वीरराघवलुनामधेयस्य धर्मपती सुधाराणीनाम्नीं चिरञ्जीविनः श्रीनिकेतानाम्नीं सायिवंशीनामधेयस्य सह कुटुम्बानां कुडिकल्लगोत्रोद्भवस्य सुब्बारावनामधेयस्य धर्मपत्नी कुमारीनाम्नीं चिरञ्जीविनः वंशीकृष्णनामधेयस्य धर्मपत्नी उमादेवीनाम्नीं चिरञ्जीविनः शाश्विकानाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवती महालक्ष्मम्मानाम्नीं सह कुटुम्बानां काश्यपसगोत्रोद्भवस्य रघुनाथनामधेयस्य धर्मपत्नी सुधानाम्नीं चिरञ्जीविनः प्रशान्तनामधेयस्य सौम्यानामधेयस्य उज्ज्वलनागरामधेयस्य सह कुटुम्बानां वात्सल्यगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायणनामधेयस्य धर्मपत्नी शिवपार्वतीनाम्नीं कुमारस्य शिवाशोकवर्धनामधेयस्य धर्मपत्नी लक्ष्मीप्रसन्नानाम्नीं चिरञ्जीविनः हन्वितानाम्नीं श्रीहितानाम्नीं सह कुटुम्बानां पश्चिन्तलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्नीं कुमारस्य गोपीनामधेयस्य धर्मपत्नी नागपल्लवीनाम्नीं चिरञ्जीविनः नागमान्वितश्रीनाम्नीं नागगौतमनन्दनामधेयस्य सह कुटुम्बानां सह कुटुम्बानां सुजमान्यजमान्यस्य पुलिचर्लगोत्रोद्भवस्य चिट्टम्मानाम्नीं कुमारस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी लक्ष्मीतिरुपतम्मानाम्नीं कुमारस्य वेङ्कटशिवनागाखिलनामधेयस्य वेङ्कटहर्षवर्धननामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य शराबन्दिराजनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्नीं कुमारस्य वेङ्कटेश्वररावनामधेयस्य सह कुटुम्बानां गोताडगोत्रोद्भवस्य नागेश्वररावनामधेयस्य धर्मपत्नी सरस्वतीनाम्नीं कुमारस्य श्रीनिवासनामधेयस्य धर्मपत्नी नागविशाराणीनाम्नीं कुमारस्य विराट्स्नेहांशनामधेयस्य सह कुटुम्बानां रघुकुलगोत्रोद्भवस्य शान्तय्यनामधेयस्य धर्मपत्नी वीरकुमारीनाम्नीं कुमारस्य शिवनागराजनामधेयस्य धर्मपत्नी चैतन्यानाम्नीं कुमारस्य दक्षितनामधेयस्य आदित्यनन्दनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य मातृकानां मुनीन्द्रम्मानाम्नीं सह कुमारस्य शिवय्यनामधेयस्य धर्मपत्नी माधुरीनाम्नीं शीघ्रमेव सन्तानप्राप्तिसिद्ध्यर्थं वल्लभलगोत्रोद्भवस्य गोपिराजनामधेयस्य धर्मपत्नी वरकुमारीनाम्नीं कुमारस्य मोहनानन्दकिशोरनामधेयस्य साई सन्तोषनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य प्रमीलानाम्नीं कुमारस्य वेङ्कटेश्वररावनामधेयस्य धर्मपत्नी लक्ष्मीनाम्नीं कुमारस्य रामगोपालनामधेयस्य धर्मपत्नी कविताञ्जलीनाम्नीं सह कुटुम्बानां वल्लभलगोत्रोद्भवस्य रविकुमारनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्नीं कुमारस्य गोपीकृष्णनामधेयस्य वेङ्कटप्रसादनामधेयस्य धर्मपत्नी तिरुपतम्मानाम्नीं चिरञ्जीविनः दिनेशनामधेयस्य लोकेशनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटराजनामधेयस्य धर्मपत्नी मङ्गम्मानाम्नीं कुमारस्य श्रीनिवासनामधेयस्य श्रीरामकृष्णनामधेयस्य धर्मपत्नी विष्णुवर्धनीनाम्नीं चिरञ्जीविनः सत्यनारायणनामधेयस्य सह कुटुम्बानां वल्लभलगोत्रोद्भवस्य कोटेश्वररावनामधेयस्य धर्मपत्नी वेङ्कटेश्वरम्मानाम्नीं कुमारस्य गोपीकृष्णनामधेयस्य सह कुटुम्बानां रेचर्लगोत्रोद्भवस्य बलरामारावनामधेयस्य धर्मपत्नी जयश्रीनाम्नीं कुमारस्य किरण्नामधेयस्य धर्मपत्नी दीप्तीनाम्नीं चिरञ्जीविनः सोहितनामधेयस्य सायिनिहान्तनामधेयस्य सह कुटुम्बानां वृजालगोत्रोद्भवस्य शेषय्यनामधेयस्य धर्मपत्नी कलावतीनाम्नीं कुमारस्य सुरेशनामधेयस्य धर्मपत्नी लक्ष्मीप्रसस्वप्नानाम्नीं चिरञ्जीविनः यशवन्तकृष्णनामधेयस्य सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्य नागराजनामधेयस्य धर्मपत्नी माधवीनाम्नीं कुमारस्य सायिचरणनामधेयस्य धर्मपत्नी यजमानस्य तरुण श्रीनिवासनामधेयस्य सह कुटुम्बानां कन्निङ्गलगोत्रोद्भवस्य वेङ्कटेश्वरलोनामधेयस्य धर्मपत्नी कमलानाम्नीं कुमारस्य वेङ्कटनागेश्वररावनामधेयस्य धर्मपत्नी अञ्जलीनाम्नीं चिरञ्जीविनः अङ्कराजनामधेयस्य सह कुटुम्बानां पुलिचर्लगोत्रोद्भवस्य श्रीरामुलुनामधेयस्य धर्मपत्नी गालम्मानाम्नीं कुमारस्य वेङ्कटचलपतिनामधेयस्य धर्मपत्नी लयश्रीनाम्नीं सत्सन्तानप्राप्तिसिद्ध्यर्थं सह कुटुम्बानां कोणालगोत्रोद्भवस्य सुरेशनामधेयस्य धर्मपत्नी नागलक्ष्मीनाम्नीं कुमारस्य वेङ्कटभूरीनाथनामधेयस्य हारिकानाम्नीं सह कुटुम्बानां सुजमान्यजमान्यस्य पूजल्लगोत्रोद्भवस्य भिक्षालुनामधेयस्य धर्मपत्नी वीरराघवम्मानाम्नीं कुमारस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी लक्ष्मीनाम्नीं कुमारस्य मणिकण्ठनामधेयस्य धरणीनाम्नीं रामकृष्णनामधेयस्य धर्मपत्नी धनलक्ष्मीनाम्नीं कुमारस्य भरतनामधेयस्य भुवनेश्वरनामधेयस्य सह कुटुम्बानां पुलिचर्लगोत्रोद्भवस्य राजुनामधेयस्य धर्मपत्नी लक्ष्मीनाम्नीं कुमारस्य सायिनामधेयस्य श्रीनिवासनामधेयस्य साई श्रीनिवासनामधेयस्य शिवसुब्रह्मण्यं नामधेयस्य मातृकानां मुक्तम्मानाम्नीं सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्य वेङ्कटेश्वरम्मानाम्नीं कुमारस्य कान्तम्मानाम्नीं कुमारस्य नागमुरलीनामधेयस्य धर्मपत्नी लास्यश्रावणीदेवीनाम्नीं कुमारस्य कुमारचैतन्यनामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटशिवगोविराजनामधेयस्य धर्मपत्नी विनीतानाम्नीं चिरञ्जीविनः शान्वीनाम्नीं श्रीवेदाद्यानाम्नीं जितेन्द्रबालषण्मुखनामधेयस्य
सह कुटुम्बानां पुरुषलगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी नागमल्लेश्वरम्मा नाम्नीं कुमारस्य नागब्रह्मज्ञ नामधेयस्य धर्मपत्नी सौन्दर्या नाम्नीं नवदीप नामधेयस्य सह कुटुम्बानां यजमान्यस्य कौण्डिन्यगोत्रोद्भवस्य भुजिबाबु नामधेयस्य धर्मपत्नी कुमारी नाम्नीं चिरञ्जीविनः मेजर नामधेयस्य नागेन्द्रकुमार नामधेयस्य वेङ्कट सीतामहालक्ष्मी नाम्नीं सह कुटुम्बानां माविल्लगोत्रोद्भवस्य भुय्यन्न नामधेयस्य धर्मपत्नी कृष्णम्मा नाम्नीं कुमारस्य लीला सुरेश बाबु नामधेयस्य सुधीर बाबु नामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य शिवय्य नामधेयस्य धर्मपत्नी वेङ्कटरमणा नाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी शिवरानी नाम्नीं चिरञ्जीविनः निकिता नागश्री विद्या नाम्नीं सह कुटुम्बानां सजमान्यजमान्यस्य कोणालगोत्रोद्भवस्य मस्तान् राव नामधेयस्य धर्मपत्नी लक्ष्साम्राज्यं नाम्नीं कुमारस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी सुजाता नाम्नीं कुमारस्य महेन्द्रवर्म नामधेयस्य रुद्रसाय मणिकण्ठ नामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी रमादेवी नाम्नीं कुमारस्य हेमन्तराज नामधेयस्य वेङ्कटशिवसाय नामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य साम्राज्यं नाम्नीं कुमारस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी नागेश्वरम्मा नाम्नीं कुमारस्य महेश बाबु नामधेयस्य जयसाई कृष्ण नामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्नी शान्तकुमारी नाम्नीं चिरञ्जीविनः लक्ष्मी गौतम नामधेयस्य ज्ञानचैतन्य नामधेयस्य लोकदुर्गा भवानी नाम्नीं सह कुटुम्बानां कोणालगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी वेङ्कटनागवर्धनी नाम्नीं कुमारस्य माधुरी नामधेयस्य पार्थिव गणेश नामधेयस्य सह कुटुम्बानां कोणालगोत्रोद्भवस्य वेङ्कटेश्वरम्मा नाम्नीं कुमारस्य वेणुगोपी नामधेयस्य धर्मपत्नी उरळम्मा नाम्नीं कुमारस्य सोमशिवकृष्ण नामधेयस्य आकाशराम नामधेयस्य सह कुटुम्बानां अस्मिन् पल्लपट्लग्रामं नामधेयस्य सर्वे जनानां भक्तजनानां क्षेमस्थैर्यधैर्यविजयभगागिरारोग्यैश्वर्याभिवृद्धिसिद्ध्यर्थं धर्मार्थ काममोक्षचतुर्विधफलपुरुषार्थफलसिद्ध्यर्थं कार्तीकमासमहापर्वदिनसमये अष्टमदिवसे प्रातःकालसमये दुर्गामल्लेश्वरस्वामिने नमः लक्ष्मीनारायणस्वामिने नमः ध्यानावाहनाति षोडशोपचारसहित पञ्चामृताभिषेकां च करिष्ये।